विश्वतः अथो ज इगुदिस्तवारे अस्मन्निधेहितं मा अवद्यधंष्ट्वगुंसहस्राक्षसदे कुदे नितिर्जसल्यानामुखा शिवो नः सुमना भव नमस्त आयुधायाना तथाय दृष्टवे उभाभ्यामुदते नमो बाह्व्यन्तवधन्वने मानो महन्तमुतमानो अर्भकं मान उक्षन्तमुतमान मान उक्षितं मा मानोपधीः पितरं मोतमातरं मानः प्रियास्तन्वोर्ररीरिख मानस्तोके तनये मान आयुखिमानो गोकुमानो अस्वे कुरीरिखः मानो भेरान्नद्रभामिनो बधीर्यविकवन्तः शतं त्वा हवामहे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उद्वारुकमिव रुकमिव बन्धनं मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवे वेदनं मा उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः। श्री करौली शंकर महादेवाय नमः। श्री संकटहरण महादेवाय नमः। यथालब्धोपचार संपूज्य काशी वासी निवासी च कालभैरव दर्शनं कोटिकन्या महादानं बिल्वपत्रं शिवार्पणम्। श्री करौली शंकर महादेवाय नमः। ॐ नमः शिवाय, ॐ नमः शिवाय, हर हर भोले नमः शिवाय। ॐ नमः शिवाय, ॐ नमः शिवाय, हर हर भोले नमः शिवाय। नमः शिवाय, ॐ नमः शिवाय, हर हर भोले नमः शिवाय। ॐ नमः शिवाय, ॐ नमः शिवाय, हर हर भोले नमः शिवाय। गंगाधरा शिव गंगाधराय हर हर भोले नमः शिवाय। गंगाधराय शिव गंगाधराय हर हर भोले नमः शिवाय। ॐ नमः शिवाय, ॐ नमः शिवाय, हर हर भोले नमः शिवाय। ॐ नमः शिवाय, ॐ नमः शिवाय, हर हर भोले नमः शिवाय। जटाधरा शिव जटाधराय हर हर भोले नमः शिवाय। जटाधराय शिव जटाधराय हर हर भोले नमः शिवाय। ॐ नमः शिवाय, ॐ नमः शिवाय, हर हर भोले नमः शिवाय। त्रिसद्गुरु पूजनम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम श्री सद्गुरुदेवाय नमः। अनंतकोटि नमस्कारान् समर्पयामि। ओम अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि बाह्यः स्मरेत पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचि पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातु पुनातु पुण्डरीकाक्षः। वाचम्य प्राणानायम्य ओम केशवाय नमः केशवो मां पुनातु। ओम नारायणाय नमः नारायणो मां पुनातु। ओम माधवाय नमः माधवो मां पुनातु। हस्तो वृक्षालोम ऋषिकेशाय नमः गोविंदाय नमः। ओम पृथिवीद्वयाधृता लोका देवी त्वं विष्णुनाधृता त्वं च धारय मां देवी पवित्रं कुरु चाशनाम्। शिखावन्दनं चिद्रूपिणि महामाय दिव्य देशमन्विते तिष्ठते विशिखामध्ये तेजो वृद्धिं कुरुष्व मे। ॐ आदित्यावसव रुद्रा विश्वदेवामृतगणातिलकं ते रक्षन्तु धर्म कामार्थसिद्धये। हस्ते क्षतपुष्पाणि गृहीत्वा भद्रसूक्तं पठेयुः। हरिः ॐ। भद्रं कर्णेभिः शृणुजाम देवा भद्रं कुशेमाक्षभृजत्राः स्थैरैरङ्गैस्तुष्टुवाग्ंसस्तनोभिर्विषेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवाजद्रानशक्रा जरसं धनूनां मा पुत्रासोजिद्रपितरो भवन्ति मानो धियारीरिखदायुर्गन्तोः अतिथिर्देवरतिथिरन्दृश्यमतिथिरमाता सपिता सपुत्राः विश्वदेवादितिः पञ्चजनादितिर्जातमदितिर्जात्वां शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वदेवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मां शान्तिरेधि जतो जतः समीहसे ततो नो भयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। श्रीमन्मः गणाधिपतये नमः। ॐ वाम हस्ते अक्षतान् गृहीत्वा पृथक् पृथक् देवानाम् अर्चनं वन्दनं कारयति। श्रीमन्महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। वाणीरणकृपाभ्यां नमः। सचीपुरन्दराभ्यां नमः। मातापिचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धिसिद्धाय श्रीमन्महागणाधिपतये नमः। अथ नमस्कृत्यं वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्मा विष्णुमहेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये श्रीमन्महागणाधिपतये नमः। दक्षिणहस्ते जलाक्षत्पुष्पद्रव्यं फलं चादाय प्रतिज्ञासङ्कल्पः त्रिवारं श्रीविष्णुमुच्चारयेत। ए रमेश कूलर चला दो यार। हरि ओम तत्सत् श्री विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुष विष्णुराज्ञा प्रवर्तमानस्य अद्य ब्रह्मणोऽह्निः द्वितीयपरार्धे श्रीश्वेतवाराकल्पे वैवस्वतमन्वन्तरे कलियुगे कल्पप्रथम चरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते सन्मुखे पिङ्गलनाम संवत्सरे उत्तरायणे सूर्ये ग्रीष्म ऋतौ महामाङ्गलप्रथमासोत्तमे मासे शुभे आषाढमासे वैशाखमासे शुक्लपक्षे अद्य दशम्यां तिथौ अमुकवासरे शुक्रवासरे अमुक नक्षत्रे अमुक योगे अमुक करणे अमुक रास्ते सूर्ये अमुक रास्ते चंद्रे अमुक रास्ते सर्वेषु ग्रहेषु यथा लग्न मुहूर्त योगकरणान्वितायां ग्रहगुणगणविष्टायां सुपुण्यतिथौ सकलशास्त्रप्राणोक्तप्राप्तिकामः परम पूज्य श्री राधारमण मिश्र महाभागानां शक्तिस्वरूपा माता कामाख्या उभयोः कृपा पात्र वत्स गोत्र परम पूज्य श्री करौली शंकर बाबा नाम्नि यजमानस्य तस्य प्रतिनिधिरूपेण अमुक गोत्रोद्वन्नः अमुक नामनस्य ब्राह्मणस्य श्रुतिस्मृतिप्राणोक्तप्राप्तिकामः श्री श्याम सदाशिव प्रीत्यर्थं रुद्राभिषेक पूजन अर्चन शक्त्यर्थं रुद्राभिषेक पूजन अर्चन संकल्पम् अहं करिष्ये वयं करिष्यामः। ॐ जज्जाग्रतो दूरमुदीति तथैव इति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्नमेव न शिवसङ्कल्पं सुसङ्कल्पसिद्धिरसु सिद्धिरसु सङ्कल्पः। अथ पृथिवीपूजनम्। ॐ शोना पृथिविनो भवान् अक्षराणि विशेषानः सर्वसुप्रथा पृथिव्यै नमः भूम्यै नमः। चंद्रमा मनसो जातचक्षुः सूर्यो जायत श्रोत्राद् वायुषा प्राणश मुखादग्निरजाय दीपस्य देवताभ्यो नमः। गजाननं भूतगणाधिसेवितं कपितजम्बूफलचारुभक्षणं उमासुतं शोकविनाशकारं नमामि विघ्नेश्वरपादपङ्कजं गणेशाम्बिकाभ्यां नमः। गन्धाक्षस्वाणि समर्पयामि। ॐ आयङ्गः पृष्ठेमसन्मातरं पुरः पितरं च परं स्वाहा। ॐ नन्दीश्वराय नमः। गन्धाक्षस्वाणि समर्पयामि। ॐ भद्रं कर्णे विशृणुजाम देवा भद्रं पश्येमाक्षा वृजत्राः स्थिरैरङ्गैस्तुष्टुवाग्ंसतनुभिर्विषेमहि देवहितं जदायुः। वीरभद्राय नमः। गन्धाक्षस्वाणि समर्पयामि पूजयामि नमस्करोमि। ॐ जतराबाणाः सम्पतन्ति कुमाराभिषिका इव तन्ने दुर्बृहस्पतिरदिति शर्मञ्जुत विश्वाहा शर्मञ्जुत। ॐ स्वामी कार्तिकेयाय नमः। गन्धाक्षस्वाणि समर्पयामि पूजयामि नमस्करोमि। ॐ वयं सोमवृते तपवनसनुगमिरुदाः प्रजावन्तः सचेमहि। ॐ कुबेराय नमः। गन्धाक्षस्वाणि समर्पयामि पूजयामि नमस्करोमि। ओजस मे सजमात्मा च मे तनुष मे शर्म च मे वर्म च मे गानि च मे सेनि च मे वरुग्नि च मे शरीराणि च मायुष मे जरा च मे। जननहीनकलवन्तां ॐ कीर्तिमुखाय नमः गन्धाक्षस्वाणि समर्पयामि। नमोऽस्तु सर्वेभ्यो ये के च पृथिवीं मनो ये अन्तरिक्षे जे देवी तेभ्यः सर्वेभ्यो नमः। नागराजाय नमः गन्धाक्षस्वाणि समर्पयामि पूजयामि नमस्करोमि। ॐ वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनासनं शवर्धं वन्दे शिवं शङ्करं भगवते सां सदाशिवाय नमः। ध्यानं समर्पयामि। अथ पञ्चवारं जलं दद्यात्। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मस्कराय च नमः शिवाय च शिवतराय च भगवते साम्ब सदाशिवाय नमः। पादयो पाद्यं हस्तयोरर्घ्यं मुखे आचमनीयं सर्वाङ्गे स्नानीयं पुनराचमनीयं जलं समर्पयामि। अथ पृथक् पृथक् द्रव्येण स्नानं कारयेत। श्रीमन्महागणाधिपतये नमः। ॐ श्री करौली शंकर महादेवाय नमो नमः। ॐ पयः पृथिव्यां वयोगधिगोपयोदिविन्दर्षे पयोधा भस्वतिः प्रदिशा सन्तु मह्यां। पया स्नानं समर्पयामि। पया स्नानान्ते शुद्धोदकस्नानं दधि स्नानम्। ॐ दधिग्रामडोकारिखं जणोरसि बाजिनः सुरभिनो मुखाग्रद्रोणायुङ्खितारिखद भगवते साम्ब सदाशिवाय नमः। श्री करौली शंकर महादेवाय नमः। दधि स्नानं समर्पयामि। दधि स्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि। ॐ घृतं मिमिक्षे घृतं सिजो निघृते षड्दो घृतं मधेदानुघृतमावहामादसु स्वाहा। घृतं वृखौक्षिव्यं घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि। ॐ नमः शिवाय भगवते साम्ब सदाशिवाय नमः। मधुस्नानं। ॐ मधुबाधारिदाय दे मधुक्षरन्ति सिन्धवः माध्वीर्णः सन्त्वोगधि मधुनग्धमुदोघसो मधुमध्वार्धिभग्रजः मधुदेवरसुनः पिता मधुबानो वनस्पतिर्मधुमां मसुसूर्यः माध्वीर्गावो भवन्तु नः। भगवते साम्ब सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि। अपाग्रसमद्वयसं सूर्ये छन्दं समाहितं मापाग्रससिजोरसम्भो गृह्णामि तममुपयाम गृहीतो सेन्द्राय द्वाजुषं गृह्णामेकतेजो निरीन्द्राय द्वाजुष्टतमं। भगवते साम्ब सदाशिवाय नमः। श्री करौली शंकर महादेवाय नमो नमः। शर्करा स्नानान्ते पञ्चामृतस्नानाम्। ॐ अपाग्रसमुदवयसं सूर्ये छन्दं समाहितं मापाग्रससिजोरसम्भो गृह्णामि तममुपयाम गृहीतो सेन्द्राध्वजुषं गृह्णामेकतेजो निरीन्द्राध्वजुष्टतमं। भगवते साम्ब सदाशिवाय नमः। श्री करौली शंकर महादेवाय नमो नमः। पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते शुद्धोदक स्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ त्वां गन्धर्वा घनस्वामिन्द्रस्वाమి बृहस्पति त्वामौघदे सोमो राजा विद्वान् लक्ष्मान्दामुचीयत। भगवते साम्ब सदाशिवाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि। अथ भस्मोदकस्नानम्। ॐ त्राजुखञ्जमद्गणेः कशपशत्राजुखं मा जद्देवे कुत्राजुखं तन्नोऽस्तु त्राजुखं मा। भगवते साम्ब सदाशिवाय नमः। श्री करौली शंकर महादेवाय नमः। भस्मोदक स्नानं समर्पयामि। भस्मोदक स्नानान्ते शुद्धोदक स्नानं विजयाशनानं विजयन्धनोकप्रदिनो विशल्यो बाणवामुदानैषन्नस्य जायिकबापुरुषिनिगङ्गधिः विजयाशनानं समर्पयामि। विजयास्नानान्ते शुद्धोदक स्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि। ॐ पुष्पोदक स्नानम्। ॐ त्राजुखञ्जन्द ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीमामृतात्। पुष्पोदक स्नानं समर्पयामि। पुष्पोदक स्नानान्ते शुद्धोदक स्नानं तीर्थोदक स्नानं गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी स्नानार्थं प्रतिगृह्यताम्। ॐ नमः शिवाय। ॐ नमः शिवाय। भगवते साम्ब सदाशिवाय नमः। श्री करौली शंकर महादेवाय नमः। हरिः ओम। भूर्भुवः करौली शंकर महादेवाय नमो नमः। अथ सर्वशुद्धोदक जलस्नानं समर्पयामि त्वरान्तेः। अथ वस्त्रोपवस्त्रम् अलङ्करणार्थे इदानीं रक्तसूत्रम्। ॐ नमः शिवाय। ॐ नमः शिवाय। हर हर भोले नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। हर हर भोले नमः शिवाय। गंगाधराय शिव गंगाधराय हर हर भोले नमः शिवाय। गंगाधराय शिव गंगाधराय हर हर भोले नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। हर हर भोले नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। हर हर भोले नमः शिवाय। ॐ भूर्भुवः मनोवस्त्रोपसंलङ्करार्थैदानीं रक्तसूत्रं समर्पयामि त्वरान्ते। यज्ञोपवीतं यज्ञोपवीतं परमां पवित्रं प्रजापतिर्या सहजं पुरस्तात् आयुष्यमग्नं प्रतिमोजशुभ्रं यज्ञोपवीतं बलमस्तु तेजः। ॐ भूर्भुवः करौली शंकर महादेवाय नमो नमः। यज्ञोपवीतं तर्पयामि श्रद्धाङ्गाचमनीयं जलं तर्पयामि त्वरान्ते। अथ पुष्पञ्च पद्मालाञ्च। ॐ मा ओषधीः प्रतिमोदतवं भगवतीः प्रतुब्बरीः अथवा इवथितवरेर्भिरुदः पारैष्णवः माल्यादीनि गन्धीनि मालित्यादीनि प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यतां। भूर्भुवस्वः करौली शंकर महादेवाय नमो नमः। त्वरान्ते पद्मां लेपनं समर्पयामि। दुर्वाङ्कुरां समर्पयामि। काण्डात् काण्डात् प्ररोहं दीपरुकपरुकतपरि। एवानोद्दूर्वे प्रतनुदात्रेण तदेन च ॐ दूर्वान् कृतां मङ्गलप्रदानानीतासौ पूजार्थं गृहाण परमेश्वर गृहाण शिवशङ्कर पूर्वसकरौली महादेवाय नमो नमः। अथ प्रार्थनापूर्वकम् अनन्तकोटिनमस्कारान् समर्पयामि। तरां ते बिल्वपत्राणि समर्पयामि। त्रिधुरं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुधं जन्मपापसंहारं बिल्वपत्रं शिवार्पणं काशीवासिनिवासी च कालभैरवदर्शनं कोटिकन्या महादानं बिल्वपत्रं शिवार्पणं। बिल्वपत्राणि समर्पयामि। शमीपत्रं समर्पयामि। ॐ शामिदाग्नीन्दुरतगर्भोधेदादितिं माधविन्नव्या जुहोतना पूर्वसकरौलीसङ्क्रमाय देवाय नमो नमः। अथ मन्दारपुष्पं समर्पयामि। तुरान्तिः अथ नानाफलद्रव्याणि समर्पयामि। अहिरिवभोगैः प्रचेति बाहुञ्जाया हेतिं परिवादमानः हस्तग्नोऽभ्यथवा वैवनान् विद्वान् पुमा पुमागुं सम्परिपातभ्यथवतः अबीरञ्च गुलालञ्च चोभाचण्डनमेव च अबीरेण कृतो देवाय यथा शान्तिं प्रयक्ष मे। पूर्वसकरौलीसङ्कर महादेवाय नमो नमः। अथ धूपम् आग्रहपयामि। तुरान्ते प्रत्यक्षदीपं सन्दर्शयामि। धूरषि धुर्वन्तं धुर्वतं ज्योतमान् धुर्वजं धुर्वजं वयं धुर्वा महादेवानां वह्निसमतमगुं सनितमं प्रवितमं जृतमन्दी बहूतमं मा धूपम् आग्रहपयामि। तुरान्ते यथ प्रत्यक्षदीपं सन्दर्शयामि। स्वप्रक्षाल्याथ नैवेद्यं निवेदयामि। ॐ मा अग्रज्योतिर्ज्योतिर्ग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निव्रचो ज्योतिर्व्रचः स्वाहा सूर्यो व्रचो ज्योतिर्व्रचः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। ॐ साज्यं च वर्तितं युक्तं मनिना योजितं मया दीपं गृहाण देवेशे त्रिलोक्ये तिमिरावहां भक्त्या दीपं प्रेक्ष्यामि देवाय परमात्मने त्राहि मां निर्याद्घोरा दीपज्योतिर्नमोऽस्तु ते। अथ दीपं सर्वयामि। तुरान्तिः यथ नैवेद्यम्। ॐ कैलासाचलकन्दरालय करी गौरी उमा शङ्करी कौमारी निगमार्थगोचर करी ओंकार बीजाक्षरी मोक्षद्वारकपाटपाटन करी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बन करी मातान्यपूर्णेश्वरी। पुरुषा क्रौलिशङ्कर महादेवाय नमो नमः। नैवेद्यं नैवेद्यान्ति आत्मीय प्रत्यात्मीय शुद्धाङ्गाचमनीयं जलं समर्पयामि। तुरान्ते करन्यासः। ॐ नस्यार्ध्यानम् ॐ नस्यात्रितम् नस्याधिकाथुरमस्य कचं नस्य नेत्रत्रावतरणस्य स्त्राय फट हस्तो प्रक्षाल्यास्ते उद्वाण कृत्वा अथ प्रार्थयेत। गलिरुण्डमालं तनो सर्पजाला महाकालकालं गणेशाधिपालं जटाजूट गंगे तरंगे विशालं शिवां शङ्करं शम्भुमीशानमीडे। ॐ पूर्वशकृतंकर महादेवाय नमः। प्रार्थना पूर्वकं नमस्कारान् समर्पयामि। तुरान्तिः अथ श्रृंगी पूजनं नमः। शृङ्गवेजपतवेदर्मगराज भीमादनो ग्रीवदाज धूर्युधाय च नमः। हन्त्रे च हनीयते च नमः। वृक्षभ्योर्गेतेभ्यो नमस्ताराय। शृङ्गिन शिवप्रिया नमो नमः। धारापात्राय नमो नमः। ध्यायतान्तपतमाणतपयामि। धारापात्रमध्ये जलं निधाय श्रीगणेशाय नमः। त्रिसरस्वते नमः। त्रिपदप्रदाय नमो नमः। गणनाथपितृगुरुपतिपज्येतान्तो नित्यं वेदवाणीं प्रवर्तयत। श्रीगणेशाय नमः। त्रिसरस्वते नमः। त्रिविधपुरुषाय नमो नमः। हरिः ओं गणानन्त्वा गणपतिगुङ्गवामहे प्रियाणन्त्वा प्रियपतिगुङ्गवामहे निधीनान्त्वा निपतिगुङ्गवामहे भोममाहं जानिकृतमातव्याधिकृतं वा गायत्री त्रिष्टुप् बृहत्भ्यः कुतोचीभिः साम्य तद्वा द्विपदा जतप्रदा त्रिपदा जतकृता च छन्दा सूचीभिः साम्य तद्वा सा सोमाः सास्निता प्रदाता परमेकारव्या पूर्वे कम्पन्तमधीरा अनुबाले बीरथ्योऽर्थमिन्ना जागृतो दूरमुदेति देवं तादु सुप्तदेवेति दूरङ्गमञ्ज्योतिखां ज्योतिरेखन्त्रिनाथकुलमज्जीनिकर्वाण्यपथो मणिकुलो जिनकबन्दिराजपूर्वं चितमन्ता प्रजानान्तर्मे मनः शिवशग्नपथो चतुर्जातो चतुमरिते कञ्चन कर्मते तिर्मे मनः शिवग्नपथो जेनेतं भूतं भुवनं भवितप्रकृतप्रतरं मा जेनचिसायते तत्पोता तन्मे मनः। ततो विकन विक्राम सहस्रनाथ पितृराजपुरका सजातो गाउ हजरे ततमा ततमा जाता अजावे हतन जजम बरहि के प्रोक्षण पुरखन जातम कृता तेन देव अयजन साध्यार्खे शचित वरुकम विदुधा पिकल्पेन्ना मुखन किम स्यात् किम बहु किम रुपात चेते ब्रह्म शुभगत बार्जन कृता ऊरु तदेशचित वैश्यापद्व्यां गुदोतरो जाता जन्मारु चतुक्षो दोर्जो जाता सुदर्दर्शनगतनाभ्य आसीत पुडुदेवतां पुरतातो तथा लोकान कल्पन चौर्गणपकादीवाजीयमत्रवतावसन्त्यासीतजमृतिमत्रतवि शप्तास्यासन् पारधे श्रीसंता कृतः दीवादमानवतपुरकोतमजनिर्देवासार्धनान्यपर्णतनाथेन महिमानत्र पूर्वेशाद्यासन् देवाः अभ्यासं प्रथा पृथिवीरथाशपंथमृताग्रे तत्र पूर्वं आना इडा विरते सुवानरा सविता देवी एतु अपि यथा जुवानं स्थानं पित्वं जगत देवदेवनिका जाददीय कच्चप्रहनोदका सर्वान्तरं देवते तडबदरमदेवते सदादात्रिवासुते कृत्योद्योर्वस्य अनन्तमन्यदुर्बाजा महनते महिमा परिस्थिताद्युमानमात्रदेवानपरमादियादिव उदितः सूर्यदेवदेव हिरण्येन तपितार्थेन देवो जाति भुवनानि प्रसन्न हरिमा भूर्भुवः ओम नमः शिवाय ते नमः भव्यमते नमः जातिर्देवता पापकाथि तेन सनमतन्त मेघं जागति जामि हुंगिरतन्त हस्ति बिबर्कसे शिवंकृत मायगुं देवर्खं जगदाधिमनुतातो अकृताक्षपतमिजताना सर्वमिज्जगदैष्मगुं समनाथता दियाबोचति भक्ता प्रथमो देव्यो विककाय सर्वं च मितर्धनेतरते पराथवा असो जधर्मरोध मंगला जेचेन गुं रुद्राभितो तत्रातर्पखगमने चोपतर्मिलिवैलोतनांगोपातिरनेतरन्दुदार्धः सदृशं डतनमतृवाताश्रमणते प्रमुञ्च धन्नमरसुव्यराक्तमर्जामजत भो उपजन्दन बालवान उतानि धन जागवा जाते तिर्मिदुटमते बौद्धधनो ते आसमान विसुतक्षम्य द्रापे अंतपते धरिण लोहित असप्रदानां मेघं पतो नामा भीरमारोमजना किञ्चनामातामदरातते यथा समते जे तीर्थानि प्रचरन्त सातन गंगला तेखं सातरि निवेदन मादनपति जे नीको विवेन्ति पात्रपद जनाना तेखं सातरि निवेदन मादनपति जे एतावन्तश भूया गुंसश्चादिथोर्दराविथरे तेखं सातरि निवेदन मादनपति नमदर जे दिव्य गमर कविवाति प्राचित दक्षिणादपति चित दोर्दोर्दवाते विनोदनो बिडियन्तु ते जन्तिकमो चरन्दर निकं निवेदन मादनपति जेन्द्र जे कामतिकवाति प्राचित दक्षिणादपति चित दोर्दोर्दवाते विनोदनो बिडियन्तु ते जन्तिकमो चरन्दर निकं निवेदन मास्वा भुवा भू वैगुं सोम प्रतीतावमानथनो प्रतापजावन्तः मेतुर्भागतरम्बिका जगतवागतर्भाग अगुसेवतो और तरमते वश्यतेतरं गजादानवतरनात्रिय सर्तन व्यवसाय भेगजं देवकं तोय प्रकाय मातुकं मे केमि केतरं गजावेत पटोदर मरवारपदनान् प्रत्यर्मक्षमावतरं गजामतिगतिपतिपदं मरवारपदनाद्यो मुक्षमावता एतदेव त्रावसन्तेन परो मूजोतो धीधरमापिनाकावता कृतबाधकं त्रायुखं मज्जदीव्यरायकं तरायकं शिवो नाम शिवादिपितानं मामैगुं तिहि निवृत्तं मुख्यनाध्याय प्रजननाथ पोकातुर्जाय हरिमा अग्निशमे घर तुझे प्राण मे प्रतिविचे दितिचे मे देशे मे दिल्या रात्री पंचमे सप्तमे सप्तमे नवचमे नवचमे एकादशमे एकादशमे त्रयोदशमे त्रयोदशमे पंचदशमे पंचदशमे सप्तदशमे सप्तदशमे नवदशमे नवदशमे नवदश एकाविंशति एकाविंशति त्रयोविंशति त्रयोविंशति मे पंचविंशति मे पंचविंशति मे सप्तविंशति मे सप्तविंशति मे नवविंशति मे नवविंशति मे एकत्रिंशति मे एकत्रिंशति मे त्रयस्त्रिंशति मे जिजेन वदम चतुर्शमे अष्टमे द्वादशमे द्वादशमे षोडशमे षोडशमे विंशतिमे विंशतिमे चतुर्विंशतिमे चतुर्विंशतिमे अष्टाविंशतिमे अष्टाविंशतिमे द्वात्रिंशतिमे खड्त्रिंशतिमे खड्त्रिंशतिमे चत्वारिंशतिमे चत्वारिंशतिमे चतुश्शतवारिंशतिमे चतुर्वारिंशतिमे जलमात्र विशेषमे पंचाविंशतिमे आर्जीनतम प्रलोजीनतम चक्षुशीलपतनं पुत्रभक्जीनतम आत्मजीनतम पक्षजीनतम सोमचरिताम च परिचन्तरं चात्वर्देवागर्मावृतं प्रजापतिवारिवाचरिचं वाचं प्रपतिं रजतप्रतितां प्राणं प्रपति चक्षुस्तोत्रं प्रपति वागोजातमे प्राणापानो जन्मे क्षितन चतुर्मर्थवातरं प्रपति तन्नो भवतु भूरसति भूर्भुवः स्वः। ओम कया नक्षत्राभूति तदा वृदा सखा कया सचित्या वृदा कथवा सदेव तदा विकृता सखिं नाम तदा कदवित्र परावत्र बाधित नो देव संचर्वत नाम रतन नम रतन नम रतन नम शन्नो वाता पोता सरसना कृदेवा पर्जन्य अर्वत समुद्र सर्वमात्रे वतन नम सनग्ति मधुबन तभि सनोवेन्द्र बल साबिनेन्द्र पोखला वाच तवत्र तोमिता संजो सन्नो देवी पृष्ठया पोभोदविते संजो सर्वेन्द्र देव न प्रतिविनो भवन रचना निमित निजक्षान तप्रथा पोष्टाम स्थानोर्दि दधातन महिरला चक्षिते जीवभाष्यो तमर्थ भाजिते नवतरे मात्र तमारम मौज शिक्षा जनता आपो जन यथा जनः द्योः शान्तिरन्तर्गुदान्तिवीर्दिवि शान्तिरापा शान्तिरोदया शान्तिवर्णतया शान्तिर्विदिवा शान्तिप्रमदान्तितर्गुं शान्तिरान्तिरथाति धामतान्तामाथान्द्रेति ॐ तीर्थदुर्गुं हमां तृतीयमाचकोर्वाणि पुतानि तमीक्षतां मद्रवाणि पुतानि तमीक्षें तृतीया चक्षा तमीक्षां तृतीयदुर्गुं जगते सजीव्या संयुक्ते जीव्या सम्मानवसे तोर्तिक्या स्वार्थिके नस्ति अतमतबन्धुता पाकोष्मभ्यगुं शिवो भवनवसे विद्युते नमस्ते तनिविदे नमस्ते भगवता स्वा समीहिते जतो दातमि ततो न भयंकरुतनागो प्रजाभ्यो प्रजया शिवत्र्यानभुक्त्या सन्तुर्यात्मे सन्तु ज्योस्मान् दिष्टजं च वयं च दिक्मातक्षुर्देवहितं प्रथाक्षुर्दा प्रथम शतं भूयश् सरदः तदा हरि ओम हरि ओम। स्वसिना इन्द्रो वृद्धद्रवाः स्वसिनः पूषा विद्ववेदाः स्वसिन्तारिक्षो अरिष्टनेमिः स्वस्तिरो बृहस्पतिर्दधातु पयः पृथिव्यां पयोखदि गोपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यं विष्णोरराडमसि विष्णोः तृप्तेस्थो विष्णोः स्योरसि विष्णो ध्रुवोऽसि वैष्णवथ विष्णवे त्वा अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता बसवो देवता रुद्रा देवता दिव्या देवता मरुतो देवता पृथ्वी देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नादिभवे भवस्मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः गलविकरणाय नमो बलविकरणाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवं शिवो नाम शिवादितिसे पिता नमस्ते अस्तु मामाहिंसेः निवर्तयाम्यायुखेनाद्याय प्रजननाय राजस्वोखा यसु प्रजास्वाय सुवीर्जाय विद्वानि देव सवितृदुरितानि परासुव। भद्रां तन्न आशुवाद्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः पार्थिवतयः शान्तिर्पृथिवीदेवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वेषां वा एकवेदनागुं रसो यस्सामा सर्वेषामेवैनामेतद्वेदाना रसेनाभिषिञ्चति। ॐ शान्ति शान्ति शान्तिः शान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु कलहरे कष्टरे दुःखरे दारिद्र्ये दुर्बुद्धिका विनाशकरे सुखरे संपत्करे नमः पार्वती पतये। हर हर महादेव। अथ उत्तरन्यासः। ॐ नमः शिवाय हृदयाय नमो नमः शिवाय स्वाहा ओम नमः शिवाय शिखाय ओम नमः शिवाय कवचाय ओम नमः शिवाय नेत्राय ओम नमः शिवाय फट हस्तो प्रक्षाल्य ॐ गङ्गातरङ्गरमणीय जटाकलापं गौरी निरन्तर विभूषितवामभागं नारायण प्रियमदाङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ॐ भगवते सांसादिवाय नमः। करौली शंकर महादेवाय नमो नमोत्तरे निर्माल्यं विसृज्य उत्तरपूजनम् अथ सर्वशुद्धोदकजलस्नानम्। ॐ नमामि समीशाननिर्वाणरूपं विभुं व्यापकं ब्रह्मवेद स्वरूपं निजां निर्गुणां निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहं निराकारमोङ्कारमूलं तुरीयं गिरा ज्ञानगोतीतमीशं गिरीशं करालं महाकालकालं कृपालं गुणागार संसारपारं नतोऽहं तुषाराद्रिसङ्कासगौरं गम्भीरं मनोभूतिकोटि प्रभाश्रीशरीर स्फुरन्मौलिकल्लोलिनी चारुगङ्गा लसद्बालबालेन्दुकण्ठे भुजङ्गा चलत्कुण्डलं भ्रूशुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगाधीशचर्माम्बरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डं अजं भानुकोटि प्रकाशं त्रयाशूलनिर्मूलनं शूलपाणि भजेऽहं भवानी पतिं। अतीत कल्याण कल्पांतकारी सदा सच्चिदानंद दाता पुरारी चिदानंद संदोह मोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी नयावदुमानाथ पादारविन्द भजन्ति अलोके परिवानराणां न तावत् सुखं शान्ति सन्तापनाश प्रसीद प्रभो सर्वभूता दिवास न जानामि योगं जपं नैव पूजा न तोऽहं सदा सर्वदा संभुतोभ्यं जरा जन्म दुःखोऽज्ञतातप्यमानं प्रभो पाहि आपन्नमामि सशम्भो प्रभो पाहि आपन्नमामि सशम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हर्तो सैत् ये पठन्ति नरा भक्त्या तेषां शम्भो प्रसीदति। हरिहर शिवाष्टोत्तरनामतृष्या नारायण गौरी मातृ पूजने च विनियोगः हस्ते पद्मानि कृत्वा प्रार्थयेत। वन्दे देवौमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणां मृगधरां वन्दे पशूनां पतिं। भगवते करोलितकर्मादिवाय नमः। प्रार्थना पूर्वकम अनंत कोटि नमस्कारांश समर्पयामि। हरिहर दरबार में उपस्थित सभी भक्तजन आचार्य जी के साथ में, गुरु जी के साथ में आप लोग भी पूजा में का उच्चारण करेंगे। हरिहर। ओम शिवाय नमः, ओम महेश्वराय नमः, ओम शंभवे नमः, ओम विनाग्ने नमः, ओम शशिशेखराय नमः, ओम वामदेवाय नमः, ओम विरूपाक्षाय नमः, ओम कवर्दिने नमः, ओम नीललोहिताय नमः, ओम शंकराय नमः, ओम शूलपाणे नमः, ओम खड्वांगने नमः, ओम विष्णुवल्लभाय नमः, ओम शिविष्ठाय नमः, ओम अंबिकानाथाय नमः, ओम श्रीकंठाय नमः, ओम भक्तवत्सलाय नमः, ओम भवाय नमः, ओम सर्वाय नमः, ओम त्रिलोकेशाय नमः, ओम शिवप्रियाय नमः, ओम उग्राय नमः, ओम कपालिने नमः, ओम कामारे नमः, मदगासुरतुनाय नमः, गंगाधराय नमः, लाटाक्षाय नमः, कालकालाय नमः, कृपानिधाय नमः, भीमाय नमः, वरदस्साय नमः, मृगवाणाय नमः, जटाधराय नमः, कैलासवासिने नमः, कवचने नमः, गुणवराय नमः, मुद्रांतकाय नमः, प्रतांगाय नमः, पद्मारुणाय नमः, पद्मविग्रहाय नमः, श्यामप्रियाय नमः, सर्वमयाय नमः, त्रयमूर्तये नमः, मनीश्वराय नमः, सर्वज्ञाय नमः, परमात्मने नमः, सोमलोचनाय नमः, ओम सूर्यलोचनाय नमः, मुगलोचनाय नमः, हरिग्माय नमः, ओम पंचभक्त्राय नमः, सदाशिवाय नमः, विश्वेश्वराय नमः, वीरभद्राय नमः, गणनाथाय नमः, प्रजापतये नमः, हिरण्यस्य नमः, दोदर्थाय नमः, वृक्षाय नमः, वृक्षाय नमः, मृगाय नमः, भुजंगभूतराय नमः, ओम भर्गाय नमः, गृधनवे नमः, गिरिप्रियाय नमः, गृतवास्य नमः, प्राराताय नमः, भगवते नमः, प्रभादेवाय नमः, मृत्युंजयाय नमः, सूक्ष्मतन्वे नमः, जगद्व्यापिने नमः, जगद्गुरुवे नमः, विवेकेशाय नमः, महासिंहजनकाय नमः, चारविक्रमाय नमः, ओम भूतपतये नमः, ओम स्थाणवे नमः, ओम हरपत्न्याय नमः, दिगंबराय नमः। दक्षधराय नमः अमराय नमः अग्नित्रिविदे नमः अव्यक्ताय नमः धातराक्षाय नमः धातृपदे नमः अपवर्गप्रदाय नमः अनंताय नमः तारकाय नमः परमेश्वराय नमः। ओम करौली शंकर महादेवाय नमः। पूजयामि नमस्करोमि। धूपं दीपं नैवेद्यं धूपं आग्रहयामि रान्ते प्रत्यक्ष दीपं सन्दर्शयामि तदुरान्ते स्वप्रक्षाल्य। ॐ नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय। मंदाकिनी सलिलचंदन चर्चिताय नंदीश्वर प्रमथनाथ महेश्वराय मंदार पुष्प बहुपुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरी वदनाब्जवृन्द सूर्याय दक्षध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भव गौतमार्य मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय। पंचाक्षरमिदं पुण्यं पठित शिवलोकमाप्नोति शिवेन समोदते। ॐ चंद्रमा मनसो जातशक्षोः सूर्यो जायत शूद्राद्वैश प्राणशमुखाग्निरजायत। जय शिव ओंकारा भज हर शिव ओंकारा ब्रह्मा विष्णु सदा शिव भोले भोलेनाथ महाशिव रांगी धारा। ॐ हर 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 महादेव। एकानन चतुरानन पंचानन राजे भोले पंचानन राजे। हंसासन गरुड़ासन हंसासन गरुड़ासन वृषवाहन साजे। ओम हर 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 महादेव। द्वि भुज चार चतुर्भुज दस भुज अति सोय भोले दस भुज अति सोय। तीनव रूप निरखता बबजिक रूप चमकता त्रिभुवन जन मोहे। ओम हर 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 महादेव। अक्षमाला वनमाला रुंडमाला धारी भोले मुंडमाला धारी। चंदन मृद मद चंगा केसर तिलक सुभंगा भाले शुभकारी। ओम हर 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 महादेव। श्वेतांबर पीतांबर वाघांबर अंगे भव वाघांबर अंगे। सनकादिक ब्रह्मादिक सनकादिक प्रभुतादिक भूतादिक संगे। ओम हर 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 महादेव। कर्मादे सुखमंडल चक्र त्रिशूल। धरता बोले डमरु त्रिशूल धरता जग करता जग हरता सुख करता दुख हरता जग पालन करता। ओम हर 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 महादेव। ब्रह्मा विष्णु सदा शिव जानत अभिवेका भोले जानत अभिवेका। अक्षर के मध्य ओंकारेश्वर मध्य तीनों एका। ओम हर हर महादेव। काशी में विश्वनाथ विराजत नंदी ब्रह्मचारी भोले बाबा त्रिपुरारी उठ दर्शन पावत बाबा जी का भोग लगावत महिमायति न्यारी। ओम हर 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 महादेव। त्रिगुण स्वामी जी की आरती जो कोई नर गावे भोले प्रेम सहित गावे। कहत शिवानंद स्वामी मन भजत हरि हर स्वामी मन वांछित फल पावे। ओम हर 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 महादेव। ओम हर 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 महादेव। जल शीतलीकरण पुष्प देवादिमं स्वात्मा आरोग्यादिबंधनं जतो जदा समीते ततो नो भयं गुरु सन्ना गुरु प्रजाभ्यो मन्ना कुमारार्धिक्य ग्रहणमस्तौ प्रक्षाल्य मंत्र पुष्पांजलिम्। ॐ जगनेश नमः धर्मान्यासन्नादेहनागं महिमानः पूर्वी साध्याः सन्ति देवाः। सुगन्धपुष्पाणि यथा करुद्भानि च पुष्पाञ्जलिर्मया दत्त गृहाणा शिवशङ्करः। यानि कानि पापानि जन्मान्तरतानि जातानि कर्माणि नश्यन्तु प्रदक्षिणायां नमः सर्वहितार्थाय जगदाधारे देवी साष्टाङ्गोऽयं प्रणामस्तु प्रयत्नेन मया कृतः। जलमादाय ओमनेन कृतेन पूजनेन अर्चनेन वन्दनेन रुद्राभिषेकर्मणा कृतेन भवानी शंकर महारुद्रप्रियतां नमः। शंकराय नमः। इंद्राय नमः। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितं विहितं वा सर्वमेतच्छमस्व। जय जय करुणाब्धे श्री महादेव शंभो। ओम यज्ञपुरुषाय नमः। गंधाक्षत पुष्पाणि समर्पयामि। भगवान भोलेनाथ की, सद्गुरुदेव भगवान की, सच्चे दरबार की, सत्य सनातन वैदिक धर्म की। नमः पार्वती पतये हर हर महादेव शंभो। Oh। सोमनाथ शिव सांब शिवा। मृत्युंजय शिव सांब शिवा। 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 ना कुछ किया न कर सके, ना कुछ करने योग। जो कुछ किया सो आपने प्रभु आप ही करने योग। सब कुछ दिया है आपने, भेंट करो क्या नाम। नमस्कार का भेंट है प्रभु, जोड़ो दोनों हाथ। दोनों हाथ मिलाई के दिया चरण में शीश। हम तो कुछ जाने नहीं प्रभु, आप जानो जगदीश। सुमन सुगंधित सुमन।